Nityanandam, we welcome all the Pratyaksha Pada Puja participants, Adi Kailaya Vasis, Balasans of the Nityananda Gurukul, all the devotees and the viewers of Nityananda TV, Facebook Live and YouTube Live for this Pratyaksha Pada Puja. To be offered the sacred divine lotus feet of the avatar of Nityanandeshwari Parashakti and Nityanandeshwara Paramashiva, His Divine Holiness Guru Mahasannidhanam Bhagavan Paramahamsa Sri Nityananda Swamiji and the Uttamottama Seva to be offered at the feet of Nityanandeshwari Parashakti Sameta Sri Nityanandeshwara Paramashiva live happening from Adi Kailasa. Bengaluru Adinam Nityanandeshwara Paramashiva Devalayam. Before we begin the Pratyaksha Pada Puja, we request all the Pada Puja participants and everyone else who is participating in this puja, physically here and online as well, to declare the following declarations with integrity and authenticity. If you agree to the following declarations, please say yes loudly. I authentically cognize, which is internally process, understand and declare the truth that the cosmic energy exists. I authentically cognize, which is internally process, understand and declare the truth that His Divine Holiness Swamiji is the embodiment and the representation of that very cosmic energy, Chinmaya Vigraha. I authentically cognize, which is internally process, understand and declare the truth that whatever I offer to the sacred divine lotus feet of His Divine Holiness Swamiji during the Pratyaksha Pada Puja will directly reach the cosmic source of energy. I authentically cognize, which is internally process, understand and declare the truth of Soham Asmi, that even when I worship, I am Him. Let us now enter into the Pratyaksha Pada Puja. Please take some flowers in your hands and keep your hands in the Namaskara Mudra. Close your eyes and offer the flowers at the feet of His Divine Holiness Swamiji at the end of the mantra as the Guru Vandanam chantings are being done. Om Nityanandam Paramasukhadam Kevalam Jnanamurtim Dvandvatitam Gagana Sadrisham Tattvamasyadi Lakshyam Ekam Nityam Vimalamachalam Sarvadhi Sakshibhutam Bhavatitam Trigunarahitam Sadgurum Tam Namami Nityanandeshwara Paramashiva Samarambham Nityanandeshwari Parashakti Madhyamam Asmadacharya Paryantam Vande Guru Paramparam Lalate Tripundri Nitilakrita Kasturi Tilakaha Sphuran Mala Dhara Sphurita Katikaupina Vasanaha Dadhano Dustaram Shirasi Phanirajam Shashikalam Pradipa Sarvesham Arunagiri Yogi Vijayate. The next is the Achamanam. Please pour one Uddharani of water into your right palm and drink the water along with the chanting of the mantra. Atmatattvam Shodhayami Swadha. Please pour another Uddharani of water into your right palm and drink the water along with the chanting of the mantra. Vidyatattvam Shodhayami Swadha. Please pour another Uddharani of water into your right palm and drink the water along with the chanting of the mantra. Shivatattvam Shodhayami Swadha. Wash your right hand. With the base of your right hand thumb, wipe your upper and lower lips from the right hand side to the left hand side twice. Om Ham Hridayaya Namaha.
Wash your right hand. With the tip of your right hand, index finger, middle finger, ring finger joined together, touch little above your upper lips, below your lower lips. With the tip of your right hand thumb and the index finger joined together, touch your right nostril, left nostril. With the tip of your right hand thumb and the ring finger joined together, touch your right eye, right ear, left ear. Wash your right hand. With the base of your right hand thumb and the little finger joined together, touch your navel, your right chest, left chest, and with all the fingers of your right hand joined together, touch the crown of your head, your right shoulder, left shoulder, and your heart center. Now please take some flowers in your right hand and clench your hands in such a way that all the fingers are completely closed, and with the knuckles of the middle finger tap the sides of your head with the chanting of the mantra Om Shuklam Varadharam Vishnum Shashivarnam Chaturbhujam Prasannavadanam Dhyayet Sarva Vighno Pashantaye. The next is pranayama. Now, as the mantras are being chanted, closing the right nostril, inhale slowly through the left nostril. Once you have inhaled fully, close both the nostrils and hold the breath inside as long as possible. Once you can no more hold, exhale through the right nostril alone very slowly. ओम हम ईशान मूर्धाय नमः ओम हिम तत्पुरुषवक्त्राय नमः ओम हम अघोर हृदयाय नमः ओम हिम वामदेव गुह्याय नमः ओम हम सद्योजातमूर्तये नमः ओम हम हृदयाय नमः ओम हिम शिरसे नमः ओम हम शिखाय नमः ओम हिम कवचाय नमः ओम हम नेत्रेभ्यो नमः ओम हस्त्राय नमः ओम हम ईशान मूर्धाय नमः ओम हिम तत्पुरुषवक्त्राय नमः ओम हम अघोर हृदयाय नमः ओम हिम वामदेव गुह्याय नमः ओम हम सद्योजातमूर्तये नमः ओम हम हृदयाय नमः ओम हिम शिरसे नमः ओम हम शिखाय नमः ओम हिम कवचाय नमः ओम हम नेत्रेभ्यो नमः ओम हस्त्राय नमः ओम हम ईशानमूर्धाय नमः ओम हम तत्पुरुषवक्त्राय नमः ओम हम अघोर हृदयाय नमः ओम हम वामदेव गुह्याय नमः ओम हम सद्योजातमूर्तये नमः ओम हम हृदयाय नमः ओम हम शिरसे नमः ओम हम शिखाय नमः ओम हम कवचाय नमः ओम हम नेत्रेभ्यो नमः ओम हस्त्राय नमः. विल नाउ एंटर इनटू द संकल्प. नाउ प्लीज keep the flower in your left palm and close it with your right palm and keep both the hands on the right thigh and sit with your head neck spine in a straight line. Close your eyes. Create a conscious will to enter into the experience of lifetimes, the Pratyakshapada Puja, as the Sankalpa Mantra is being chanted now. Om Mamo Pata Samasta Durita Kshayadvara Shri Sadguru Prityartham Shri Nityanandeshwari Parashakti Sameta Shri Nityanandeshwara Paramashiva Prityartham शुभे शोभने मुहूर्ते अद्य ब्रह्मणः द्वितीय परार्धे श्री श्वेतवराह कल्पे वैवस्वत मन्वंतरे अष्टाविंशतितमे नित्ययुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भारतखंडे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादीनां षष्ट्याः संवत्सराणां मध्ये विलम्बिनाम संवत्सरे दक्षिणायने परमशिवोऽहमृतौ तुलामासे शुक्लपक्षे चतुर्थ्यां शुभतिथौ भानुवासरयुक्तायां मूलानक्षत्र सुकर्म योग वणिजकरण एवं गुण विशेषण विशिष्टायाम अस्याम शुभतिथौ नित्यानंद गोत्रोद्भवस्य निजार यूनिस नामधेयस्य नीडल यूनिस नामधेयस्य आमल हमी हमदेह नाम्न्याः तग्रीद यूनेस नामधेयस्य सकुटुंबस्य च
श्री कैलासोन्नत द्वादशांत श्यामला पीठारूढ श्री मीनाक्षी सुंदरेश्वरा भिन्न स्वरूप परशिव पुत्र रत्न कुमार गुरुमन्य तुल्यावतार श्री पार्वती स्तन्यपान लब्ध दिव्य ज्ञान विश्रुत सकल निगमागम सारभूत द्राविड वेद प्रवर्तक श्रीमत् परम शिव करुणा समधिगत मुक्तामय चतुरश्रयान स्थापक शैव समय कर्त्र सर्वज्ञ पीठारूढ श्री जगद्गुरु श्री ज्ञान संबंध देशिक स्वामिनां अवतार भूत तत्पुनरुद्धृत सर्वज्ञ पीठारूढ तज्ञान साम्राज्य शासक त्रिनवत्युत्तर द्विशत तम गुरु महासन्निधान महानिर्वाणी पीठस्य अष्टोत्तर सहस्र श्री महामंडलेश्वर श्रीमत् परमहंस परिव्राजक आचार्यवर्य सच्चिदानंद प्रणव स्वरूप श्रोत्रिय ब्रह्मनिष्ठ नित्योत्सव नित्यमंगल नित्यकल्याण नित्यरजित नित्यानंद पीठ महासंस्थान महासिंहासन पीठ कर्त्र जगद्गुरु भगवान श्रील श्री परमहंस नित्यानंद श्री ज्ञान संबंध देशिक परमाचार्य स्वामी भगवत्पादाचार्य प्रीत्यर्थं परमहंस नित्यानंद पादारविन्दयोः भक्ति सिद्ध्यर्थं गुरुकृपाकटाक्ष सिद्ध्यर्थं क्षेमस्थैर्य वीर्य विजय आयुरारोग्य ऐश्वर्याणां अभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं मम समस्त दुरितोपशान्त्यर्थं समस्त मंगलावाप्त्यर्थं श्री सद्गुरु प्रसादेन सकुटुंबस्य ज्ञान वैराग्य जीवन मुक्ति प्राप्त्यर्थं श्री सर्वदेव देवी स्वरूप सद्गुरु नित्यानंद देव प्रत्यक्ष पाद पूजां करिष्ये. Now drop off the flowers from your hands and wash your hands with a little water. Apa upasprishya. Now please take the bell in your left hand and ring it vibrantly, keeping the bell near your chest. Agamarthantu devanam gamanarthantu rakshasam ghantanadam karomyadau devata ahvanalanchanam ghanta devata bhyo namaha. The next is the manasa puja, the internal worship. Please take a flower in your right hand and keep both your hands in the kurma mudra in front of your chest. And sit with your head, neck, spine in a straight line. Close your eyes. Remember His Divine Holiness Swamiji seated in the lotus of your heart, the Anandagandha, the space between your heart center and the navel center. Offer your heartfelt gratitude at the feet of His Divine Holiness Swamiji in the form of internal worship as the Manasa Puja mantras are being chanted now. ॐ हृत्पद्ममासनं दद्यात् सहस्रारच्युतामृतैः पाद्यं चरणयोर्दद्यात् मनस्तु अर्घ्यं निवेदयेत् तेन अमृतेन आचमनीयं स्नानीयं तेन च स्मृतम् आकाशतत्त्वं वस्त्रं स्यात् गन्धस्यात् गन्धतत्त्वकं चित्तं प्रकल्पयेत् पुष्पं धूपं प्राणान् प्रकल्पयेत् तेजस्तत्त्वं च दीपार्थं नैवेद्यं स्यात् सुधां बुधिः अनाहतध्वनिर्घण्टा वायुतत्त्वं च चामरम् सहस्रारंभवेच्छत्रं शब्दतत्त्वं च गीतकं नृत्यमिन्द्रियकर्माणि चाञ्चल्यं मनसस्तथा सुमेखलां पद्ममालां पुष्पं नानाविधं तथा अमायाद्यैर्भावपुष्पैः अर्चयेद्भावगोचरं
अमायम मनहंकारम आरागम अमदम तथा अमोहकम अदम्भंच अद्वेषाक्षोभकौ तथा अमात्सर्यम अलोभंच दशपुष्पम विदुर्बुधाः अहिंसा परमं पुष्पम पुष्पमिंद्रिय निग्रहः दया पुष्पम क्षमा पुष्पम ज्ञान पुष्पं च पंचमं इति पंचदशैर् भाव पुष्पैः संपूजयेत् सद्गुरुम्। Slowly open your eyes and offer the flowers at the feet of His Divine Holiness Swamiji. We will now be entering into the Upachara Puja, the external worship. The first offering is Asanam, the offering of seat for His Divine Holiness Swamiji. Now please take some flowers in your right hand and offer the flowers at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Asanam Om Sarvabhutantarasthaya Sarvabhutantaratmane Kalpayamyupaveshartham Asanam Te Namo Namaha ॐ ह्रीं इदं सुवर्णासनं सर्वदेवदेवी स्वरूपाय सद्गुरुनित्यानन्दाय नमः। The next offering is Swagatam, welcoming His Divine Holiness Swamiji. Now please take some flowers in your right hand and offer the flowers at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. स्वागतम् ओम शांतत्वात् सर्वकर्तृत्वात् भावो परतिकारणात् शिव उक्तो महातंत्र मंत्र विद्भिः सदा शिवः तस्मै शिवाय गुरवे वीतराग कलाय वै अमेयत्वादनन्तोऽयम् अजत्वाच्च प्रकीर्तितः यस्य दर्शनमिच्छन्ति देवा स्वाभीष्टसिद्धये तस्मै ते परमेशान स्वागतं स्वागतं प्रभो अद्य मे सफलं जन्म जीवनं सफलाः क्रियाः स्वागतं यत्त्वया तन्मे तपसां फलमागतम् ॐ ह्रीं सर्वदेवदेवी स्वरूप सद्गुरु नित्यानंद देव स्वागतम सुस्वागतम ते। The next offering is Padyam, the offering of water for washing the feet of His Divine Holiness Swamiji. Now please take one udharani of water in your right palm and in your right hand and offer it at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. पाद्यम् ओम् यद्भक्तिलेश संपर्कात् परमानंद संप्लवः तस्मै ते परमेशान पाद्यम् शुद्धाय कल्पये ओम् ह्रीं एतत्पाद्यम् सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय नमः। The next offering is Arghya. Please take the conch with the Arghya in your hands and offer the Arghya at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Arghyah Om Durvakshata Samayuktam Bilvapatram Tathaparam Shobhanam Shankhapatrastham Grihanarghyam Maheshwara ॐ ह्रीं येषोऽर्घ्यः सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय स्वाहा। The next offering is Achamaniyam, the offering of water for mouthwash. Now please take one udharani of water in your right hand and offer the water at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. आचमनीयम् ॐ मन्दाकिन्यास्तु यद्वारि सर्वपापहरं शुभम् गृहाणाचमनीयम् त्वं मया भक्त्या निवेदितम्
ॐ ह्रीं इदम् आचमनीयोदकम् सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय स्वधा. The next offering is Madhuparka. Now please take the Madhuparka in your right hand and offer it at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Madhuparkaha Om Sarvakalmasha Nashaya Paripurna Sudhatmakam Madhuparkamimam Deva Kalpayami Prasidame Om Hrim एष मधुपर्कः सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय स्वधा. द नेक्स्ट ऑफरिंग इज गंधतैलम, द ऑफरिंग ऑफ सेंटेड ऑयल. नाउ प्लीज टेक द सेंटेड ऑयल इन योर राइट हैंड एंड ऑफर इट एट द फीट ऑफ हिज डिवाइन होलीनेस स्वामीजी अलॉन्ग विद द चैंटिंग ऑफ द मंत्र. गन्धतैलम् ॐ स्नेहं गृहाण स्नेहेन लोकानां हितकारक सर्वलोकेषु शुद्धस्त्वं ददामि स्नेहमुत्तमम् ॐ ह्रीं इदं गन्धतैलं सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय निवेदयामि. The next offering is Snaniyam, the offering of sacred bath. Now please take one Uddharani of water in your right hand and offer the water at the feet of His Divine Holiness Swamiji along with the chanting of the mantra, and please ring the bell with your left hand while doing so. Snaniyam Om इदं सुशीतलं वारि स्वच्छं शुद्धं मनोहरं स्नानार्थं ते मया भक्त्या कल्पितं प्रतिगृह्यताम् ॐ ह्रीं इदं स्नानीयोदकं सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय निवेदयामि. The next offering is Vastram, the offering of clothes. Now, please take the cloth offering in your right hand and offer it at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Vastram Om Maya Chitrapata Channa Nija Guhyoru Tejase निरावरण विज्ञाय वासस्ते कल्पयाम्यहम् ॐ ह्रीं इदं वस्त्रोत्तरीयं सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय निवेदयामि. द नेक्स्ट ऑफरिंग इज आभरणम्, द ऑफरिंग ऑफ ज्वेलरी. Now please take the jewelry in your right hand and offer it at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Abharanam Om Swabhava Sundarangaya Nana Shaktyashrayayate Suvarnam Bhushanam Dubhyam Kalpayami Prasidame Om Hrim Idam Suvarnabharanam सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय निवेदयामि. द नेक्स्ट ऑफरिंग इज गंधा, द ऑफरिंग ऑफ सैंडलवुड पेस्ट. नाउ प्लीज टेक द सैंडलवुड पेस्ट इन योर राइट हैंड रिंग फिंगर एंड ऑफर इट एट द फीट ऑफ हिज डिवाइन होलीनेस स्वामीजी अलॉन्ग विद द चैंटिंग ऑफ द मंत्र. गंधः ॐ शरीरं ते न जानामि चेष्टां नैव च नैव च मया निवेदितान् गन्धान् प्रतिगृह्य विलिप्यताम् ॐ ह्रीं एष गन्धः सर्वदेवदेवी स्वरूपाय सद्गुरु नित्यानन्दाय नमः.
The next offering is Pushpam, the offering of flowers. Now please take some flowers smeared with sandalwood paste in your right hand and offer the flowers at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Pushpam Om Turiyavana Sampannam Nana Gunamanoharam Ananda Saurabham Pushpam Grihyatam Idamuttamam Om Hrim Yetani Sachandana Pushpani Sarvadeva Devi Swarupaya Sadguru Nityanandaya Vaushate. The next offering is Bilva Patram, the offering of Bilva leaves. Now please take the Bilva leaves smeared with sandalwood paste in your right hand and offer the Bilva leaves at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Bilvapatram Om Amritodbhavam Shri Vriksham Shankarasya Sadapriyam Bilvapatram Prayachami Pavitram Te Sureshwara Om Hrim Yetani Sachandana Bilvapatrani Sarvadeva Devi Swarupaya Sadguru Nityanandaya Vaushate. The next offering is Tulasi Patram. Please take the Tulsi leaf smeared with sandalwood paste in your right hand and offer it at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Tulasi Patram Om Namaste Bahurupaya Varadamurtaye Paramatmane Swaha Om Hrim Idam Sachandana Tulasi Patram Sarvadeva Devi Swarupaya Sadguru Nityanandaya Namaha. The next offering is Dhupa, the offering of incense. Now please take the lit incense sticks in your right hand and slowly wave towards His Divine Holiness Swamiji in a clockwise manner along with the chanting of the mantra, and please ring the bell with your left hand while doing so. Dhupaha Om Vanaspati Raso Divyo Gandhadhya Sumanoharaha Agreyas Sarva Devanam Dhupoyam Pratigrihyatam Om Hrim Yesha Dhupaha Sarvadeva Devi Swarupaya Sadguru Nityanandaya Namaha. The next offering is Deepa. Now please take the lit lamp in your right hand and slowly wave towards His Divine Holiness Swamiji in a clockwise manner along with the chanting of the mantra, and please ring the bell with your left hand while doing so. Deepaha Om Suprakasho Mahadeepaha Sarvatastimirapaha Sabahyabhyantarajyotirdeepoyam Pratigrihyatam Om Hrim Yesha Deepaha Sarvadeva Devi Swarupaya Sadguru Nityanandaya Namaha. The next offering is Naivedyam, the offering of food. Now please take one Udharani of water in your right hand and hover it clockwise over the Naivedyam, the food offering, and offer the water at the feet of His Divine Holiness Swamiji at the end of the mantra. Naivedyam Om Naivedyam Vividham Deva Sharkaradi Vinirmitam Maya Niveditam Bhaktya Grihana Parameshwara Om Hrim Idam Sopakarana Naivedyam Sarvadeva Devi Swarupaya Sadguru Nityanandaya Nivedayami. The next offering is Paniyam,
the offering of water for drinking. Now please take one Udharani of water in your right hand and offer the water at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Paniyam Om Samasta Deva Devesha Sarva Triptikaram Param Akhandananda Sampurnam Grihana Jalamuttamam Om Hrim Idam Panarthodakam Sarvadeva Devi Swarupaya Sadguru Nityanandaya Namaha. The next offering is Punarachamaniyam, the offering of water for washing the hands and the mouth. Now please take one Udharani of water in your right hand and offer the water at the feet of His Divine Holiness Swamiji along with the chanting of the mantra. Punarachamaniyam Om Uchishtamapya Shuchirvayasya Smaranamatrataha Shuddhimapnoti Tasmaite Punarachamaniyakam Om Hrim Idam Punarachamaniyodakam Sarvadeva Devi Swarupaya Sadguru Nityanandaya Swaha. The next offering is Aratrikam, the offering of Arati to His Divine Holiness Swamiji. Now please take the Arati in your right hand and wave it towards His Divine Holiness Swamiji in a clockwise manner and please ring the bell with your left hand while doing so. Aratrikam. Om Hrim Yesha Deepa Mala Sarvadeva Devi Swarupaya Sadguru Nityanandaya Namaha. Om Rajadhirajaya Prasahya Sahine Namo Vayam Vai Shravanaya Kurmahe Same Kaman Kama Kamaya Mahyam Kameshwaro Vai Shravano Dadatu Kuberaya Vai Shravanaya Maharajaya Namaha. Karpura Gauram Karunavataram Samsarasaram Bhujagendraharam Sadavasantam Hridayaravinde Bhavam Bhavani Sahitam Namami Bhavam Bhavani Sahitam Namami Bhavam Bhavani Sahitam Namami. Aratrikam Samarpayami Satguru Charana Kamalebhyo Namaha. The next offering is Pushpanjali. Now please take some flowers in your hands and keep your hands in the Anjali Mudra. Close your eyes till the end of the mantra and offer your heartfelt gratitude in the form of Pushpanjali at the end of the mantra at the feet of His Divine Holiness Swamiji. Pushpanjalihi Gurur Brahma Gurur Vishnu Gurur Devo Maheshwaraha Guru Sakshat Param Brahma Tasmai Shri Gurave Namaha. Akhanda Mandala Karam Vyaptam Yena Characharam Tatpadam Darshitam Yena Tasmai Shri Gurave Namaha. Ajnana Timirandhasya Jnananjana Shalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Aneka Janma Samprapta Karma Bandha Vidahine Atma Jnana Pradanena Tasmai Shri Gurave Namaha. Mannatha Shri Jagannatho Madguru Shri Jagadguru Mamatma Sarvabhutatma
तस्मै श्री गुरवे नमः ईश्वरो गुरुरात्मेति मूर्तिभेद विभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः नित्यानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यं एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि पुष्पाञ्जलिं समर्पयामि सद्गुरुचरणकमलेभ्यो नमः ॐ नित्यानन्दम्
शिव देवा नित्य ब्रह्म विष्णु शिव देवा
Thank you.
The next is the Paramashivoham Advaita Darshanam. Now, as the Paramashivoham Oneness capsule is being played, look carefully through your third eye, intensely but gently and lightly, like how you would look at a rose. Devadevottama Devata Sarvabhoma Akhilanda Koti Brahmanda Nayaka Shri Nityanandeshwari Parashakti Sameta Shri Nityanandeshwara Paramashiva Paramashivoham Advaita Darshana Priya Paramashivoham Advaita Darshanam Avadharaya. Thank you.
After the much-discussed Statue of Unity, now Uttar Pradesh Chief Minister Yogi Adityanath is reportedly gearing up to build a 151-meter-tall statue of Lord Rama in Ayodhya. The statue, which would be visible from all parts of the city, would be the tallest Lord Rama statue in the world. Researcher Shakib Saleem says Diwali is not from Hinduism. It is not a religious festival. Others claim yoga is not Hindu, Ganga is not alive, Holi should not have colors, Abhishekam should not have milk, Sabarimala must have young women, Sanskrit oppresses people, temples are just stone buildings, Kama Sutra glorifies lust, deities are not living, Kumbh Mela should become secular, Hindus are superstitious, conscious beings are just humans. The segregation and isolation, relentless persecution of Hindu lifestyle goes on, sometimes unabetted. But Hinduism obviously has roots, real roots and real strength. We find 1 billion galvanized Hindus within the border of a single country, demonstrating in stone the legacy of millions of years of real spiritual power and real life understanding in an entire civilization. Multiple civilizations of dharmic reality, righteous living revealed from the very fabric of time and space itself. To destroy Hinduism, she needs to be cut at the root. When the British cut out Gurukul, they created a society of Hindus in name only, non-practicing Hindus, Hindus who call themselves Hindus but don't know why or what to do, or the meaning of the root of real Sanatana Hindu Dharma. Some Hindus today are actually afraid of those who express their conscious spiritual power, the Shaktis of the yogic traditions. Anti-Hindu forces, Rakshasas, stand no chance against Vedamata, so Hinduism is always framed as scary and disconnected from society, or it is deemed as secular and non-religious in nature. Both methods are used by anti-Hindus to disconnect Hindus from their source, to segregate, isolate, confuse, and destroy the Hindu way of life. Technology is constantly evolving, allowing us to do more and more in less time, but yet, we still feel empty and disconnected from people and life around us. We constantly search for the secret of fulfillment in various ways, searching how to have the ultimate experience. We need a permanent solution, and that solution is oneness, union with the divine. Authentic yoga is the only path to powerfulness and to experience union with the divine. Paramashiva. Nityananda Yoga is the revival of authentic yoga, where all 12 components of yoga are experienced. This authentic yoga has a backbone of 4 levels of yoga with 12 inbuilt components. His Divine Holiness is also revealing various other ancient dimensions of yoga that exist on the pole, rope, ground, water, air, and more. The revival of these authentic forms of yoga allows you to experience the anti-sex with Paramashiva, which is described in the sacred scriptures of Shastanga Yoga. It literally guides one to a super conscious breakthrough. Then,
Only the true experience of yoga happens through the manifestation of the powers of Paramashiva. This is how authentic yoga is identified. Come experience the ultimate in all the dimensions of your life. Paramashivoham. Paramashivoham. Om Nityananda Paramashivoham. The next offering at the feet of Shri Nityanandeshwari Parashakti Sameta Shri Nityanandeshwara Paramashiva is the offering of the Sangeeta Seva. Devadevottama Devata Sarvabhauma Akhilanda Koti Brahmanda Nayaka Shri Nityanandeshwari Parashakti Sameta Shri Nityanandeshwara Paramashiva Sangeeta Priya Sangeetam Avadharaya. Nityanandam paramasukadam kevalam jnanamurtim dvandvatitam gaganasadrisham tatvamasyadilaksham ekam nityam vimalamachalam sarvadhi sakshibhutam Bhavatitam Trigunarahitam Satgurum Tam Namami. Deva Devottama Dina Samrakshaka Deva Devottama Dina Samrakshaka Deva Devottama Dina Samrakshaka Deva Devottama Dina Samrakshaka Deva Adi Deva Nityananda Deva Adi Deva Nityananda Deva Adi Deva Nityananda Deva Adi Deva Nityananda Shri Nityananda Kripa Maya Shri Nityananda Kripa Maya Shri Nityananda Kripa Maya Shri Nityananda Kripa Maya Patito Dhara Papa Vidura Patito Dhara Papa Vidura Patito Dhara Papa Vidura Patito Dhara Papa Vidura Nitya Purisha Nityananda Nitya Purisha Nityananda Nitya Purisha Nityananda Nitya Purisha Nityananda Shri Nityananda Kripa Maya Shri Nityananda Kripa Maya Shri Nityananda Kripa Maya Shri Nityananda Kripa Maya Basma Vibhushita Bhava Bhayanashaka Basma Vibhushita Bhava Bhayanashaka Basma Vibhushita Bhava Bhayanashaka Basma Vibhushita Bhava Bhayanashaka Shri Nityananda Daya Bhaya Shri Nityananda Daya Bhaya Shri Nityananda Daya Bhaya Shri Nityananda Daya Bhaya
देवदेवोत्तम दीन संरक्षक देवदेवोत्तम दीन संरक्षक देवाधिदेव नित्यानंद देवाधिदेव नित्यानंद देवाधिदेव नित्यानंद देवाधिदेव नित्यानंद श्री नित्यानंद कृपामया श्री नित्यानंद कृपामया श्री नित्यानंद कृपामया श्री नित्यानंद कृपामया देवदेवोत्तम दीन संरक्षक देवदेवोत्तम दीन संरक्षक देवदेवोत्तम दीन संरक्षक देवदेवोत्तम दीन संरक्षक The next offering at the feet of Sri Nityanandeshwari Parashakti Sameta Sri Nityanandeshwara Paramashiva is the offering of the Nitya Seva. Devadevottama Devata Sarvabhauma Akhilanda Koti Brahmanda Nayaka Sri Nityanandeshwari Parashakti Sameta Sri Nityanandeshwara Paramashiva Nitya Priya Nityam Avadharaya देवोत्तम श्री नित्यानंदेश्वर परमशिव is the offering of the Nitya Seva. Deva Devottama Devatasa Vallikkanavan Perai Vallipokar Sonnalum Vallikkanavan Perai Vallipokar Sonnalum Vallikkanavan Perai குடிக்குலாவி மெத்த குகனுடு வாழ்ந்ததெல்லாம்
भुवस्वरिति वा एतास्तिस्रो व्याहृतयः तासामुहस्मैतां चतुर्थीं महाचमस्यः प्रवेदयते मह इति तद्ब्रह्म स आत्मा अङ्गान्यन्या देवता आह भूरिति वा अयं लोकः भुव इत्यन्तरिक्षं सुवरित्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्यः मह इति चन्द्रमा चन्द्रमसा वाव सर्वाणि ज्योतींषि महीयन्ते भूरिति वार्चः भुव इति सामानि सुवरिति यजोगुंसि मह इति ब्रह्म ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भुव इत्यपानः सुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे ए प्राणा महीयन्ते तावा एताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः तायो वेद स वेद ब्रह्म सर्वैस्मि देवा बलिमा वहन्ति स य एषो ओन्तर्हृदय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्बते सेन्द्रयोनिः यत्रासो केशान्तो विवर्तते व्यपोह्य शीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वाराज्यम् आप्नोति मनसस्पतिं वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्तत्तो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दं शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्व पृथिव्यन्तरिक्षं द्यो दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मं प्राणो व्यानोपान उदानः समानः चक्षुश्रोत्रं मनो वाक्त्वक् चर्ममागुंसग्स्नावास्ति मज्जा एतदधिविदाय ऋषिरवोचते पाङ्क्तं वा इदगुं सर्वं पाङ्क्तेनैव पाङ्क्तग्स्पृणोतीति ओमिति ब्रह्म ओमितीदगुं सर्वम् ओमित्येतदनुकृति वा हस्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सगुंसन्ति ओमित्यध्वर्युः प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्रह्मणा प्रवक्षन्नाः ब्रह्मोपा आप्नुवन्ति ब्रह्मैवोपा आप्नोति ॐ यश्छन्दसां ऋषभो विश्वरूपः छन्दोऽभ्योध्यमृता सम्बभूव समेन्द्रो मेदया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणम् जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मण कोशोऽसि मेधया हितः श्रुतं मे गोपाय ॐ शान्तिश्शान्तिश्शान्तिः ॐ तच्छञ्योरावृणीमहे गातुर्यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः
ऊध्वन्दिकातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावीत् तद्वक्तारमावीत् आवीमाम् आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ नमो वाचे याचोदितायाचानुदितारस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमर्षिभ्यो मन्त्रविद्भ्यो मन्त्रपतिभ्यो मामामृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहमृषीं मन्त्रकृतो मन्त्रपतीं परादां वैश्वदेवीं वाचमुद्यासगुं शिवामदस्तां जुष्टां देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरण उपस्तृण उपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयासं प्राणापानो मृत्युर्मापातं प्राणापानो मामाहाशिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्या मनुष्येभ्यस्तं मा देवा भवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ भृगुवै वारुणिः वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तस्मा एतत्प्रोवाच अन्नं प्राणं चक्षुश्रोत्रं मनोवाचमिति तगुंहोवाच यतो वा इमानि भूतानि जायन्ते येन जातानि जीवन्ति यत्प्रयत्यभिविशन्तीति तद्विजिज्ञासस्व तद्ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा अन्नं ब्रह्मेति व्यजानात् अन्नाद्येव कल्विमानि भूतानि जायन्ते अन्नेन जातानि जीवन्ति अन्नं प्रयत्यभिशंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अदेहि भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्मविजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा प्राणो ब्रह्मेति व्यजानात् प्राणाद्येव कल्विमानि भूतानि जायन्ते प्राणेन जातानि जीवन्ति प्राणं प्रयत्यभिशंविशन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीः भगवो ब्रह्मेति तगुंहोवाच तपसा ब्रह्मविजिज्ञासस्व तपो ब्रह्मेति सतपोतप्यत सतपस्तप्त्वा मनो ब्रह्मेति व्यजानात्
मनसो ह्येव खल्विमानि भूतानि जायन्ते मनसा जातानि जीवन्ति मनः प्रयत्य विषं विसन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति तगुं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपो तप्यत सतपस्तप्त्वा विज्ञानं ब्रह्मेति व्यजानात् विज्ञानाद्येव कल्विमानि भूतानि जायन्ते विज्ञानेन जातानि जीवन्ति विज्ञानं प्रयत्य विषं विसन्तीति तद्विज्ञाय पुनरेव वरुणं पितरमुपससार अधीहि भगवो ब्रह्मेति सतगुं होवाच तपसा ब्रह्म विजिज्ञासस्व तपो ब्रह्मेति सतपो तप्यत सतपस्तप्त्वा आनन्दो ब्रह्मेति व्यजानात् आनन्दाद्येव कल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ति आनन्दं प्रयत्य विषं विशन्तीति शैशाभा आर्गवी वारुणी विद्या परमे व्योमं प्रतिष्ठिता य एवं वेद प्रतिष्ठति अन्नवानन्नादो बहिद्भवति महान् भवति प्रजया पशुभिः ब्रह्मवर्चसेन महान् कीर्त्या अन्नं न निन्द्यात् तद्व्रतं प्राणो वा अन्नं शरीरमन्नादं प्राणो प्राणे शरीरं प्रतिष्ठितं शरीरे प्राणः प्रतिष्ठितिः तदेतदन्नमन्ने प्रतिष्ठितं स य एतदन्नमन्ने प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान् कीर्त्या अन्नं दपरिचक्षीत तद्व्रतम् आपो वा अन्नं ज्योतिरन्नादम् अप्सु ज्योतिः प्रतिष्ठितं ज्योतिष्यापः प्रतिष्ठिताः तदेतदन्नमन्ने प्रतिष्ठितं स य एतदन्नमन्ने प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्वर्चसेन महान् कीर्त्या अन्नं बहुगुर्वीत तद्व्रतं पृथिवी वा अन्नम् आकाशोऽन्नादः पृथिव्यामाकाशः प्रतिष्ठतः आकाशो पृथिवी प्रतिष्ठिता तदेतदन्नमन्ये प्रतिष्ठितं स य एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठति अन्नवानन्नादो भवति महान् भवति प्रजया ब्रह्मवर्चसेन महान् कीर्त्या ॐ सहनाववतु सहनो भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिश्शान्तिश्शान्तिः भीषास्माद्वातः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति शैशानन्दश्च मीमागुंसा भवति युवास्यात् साधु युवाध्यायकः आशिष्टो दृढिष्टो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुषा आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः ॐ गन्धद्वारा दुरादर्शा नित्यपुष्टाङ्गरीषिणीमीश्वरीगं सर्वभूतानां तामिहोपह्वये श्रियम्
I bless you all. Let you all open all your three eyes and manifest the powers of Mahasadashiva. Om Nityananda Paramashivoham. Om Nityananda Paramashivoham. Om Nityananda. ओम अघोरे एभ्यो थघोरे एभ्यो घोर घोरधरेभ्यः सर्वेभ्य सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः श्रीवल्लीदेवसेनासमेत श्री सुब्रह्मण्य स्वामिने नमः धूपमाघ्रापयामि। अथ दीपः मुदीप्य स्वजातवेदोपग्निर्नर्तममापशोकश्च मख्यमावहजीवनं च दिशो दिशा मानो हिंसि जातवेदो गामश्वं पुरुषं जगत् अभिप्रदज्ञागहि श्रिया मापरिपादय श्रीवल्लीदेवसेनासमेत श्रीसुब्रह्मण्यस्वामिने नमः दीपं दर्शयामि। अथ नैवेद्यम् ओं वम अमृते अमृतोद्भवे अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा श्रीवल्लीदेवसेनासमेत श्रीसुब्रह्मण्यस्वामिने नमः अमृतं महानैवेद्यं निवेदयामि। कर्पूरनीराजनम् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्। ईशान सर्वविद्यानाम् ईश्वरसर्वभूतानां ब्रह्माधिपतिब्रह्मणोऽधिपतिब्रह्म शिवो मे अस्तु सदा शिवोम् श्रीवल्लीदेवसेनासमेत श्रीसुब्रह्मण्यस्वामिने नमः कर्पूरनीराजनं सन्दर्शयामि। ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् नित्यानन्द परमशिवोऽहम् ॐ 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 नित्यानन्द परमशिवोऽहम्
नित्यानंद परम शिवोऽहम् ॐ नित्यानंद परम शिवोऽहम् ॐ नित्यानंद परम शिवोऽहम् कनकनिभ शरीरं कर्णभूषेण रत्नं सरसिज समवक्त्रं सर्वरत्नादिभूषं कटितल कनकवस्त्रं नूपुरं पादबन्धं अभयवरद वज्र शक्तिहस्तं कुमारम् ॐ स्कन्दाय नमः ॐ गुहाय नमः ॐ षण्मुखाय नमः ॐ फालनेत्रसुताय नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ कृत्तिकासूनवे नमः ॐ शिखिवाहनाय नमः ॐ द्विषद्भुजाय नमः ॐ द्विषन्नेत्राय नमः ॐ शक्तिधाराय नमः ॐ पीसितसप्रभं जनाय नमः ॐ तारकासुरसंहारिणे नमः ॐ रक्षोबलविमर्दनाय नमः ॐ मत्ताय नमः ॐ प्रमत्ताय नमः ॐ उन्मत्ताय नमः ॐ सुरसैन्यसुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्रज्ञाय नमः ॐ कृपालवे नमः ॐ भक्तवत्सलाय नमः ॐ उमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चधारणाय नमः ॐ सेनान्ये नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शङ्करात्मजाय नमः ॐ शिवस्वामिने नमः ॐ स्वामिनाथाय नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्तये नमः ॐ अक्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुताय नमः ॐ शरोद्भूताय नमः ॐ पवकात्मजाय नमः ॐ गणस्वामिने नमः ॐ आत्मभुवे नमः ॐ जृम्भाय नमः ॐ प्रजृम्भाय नमः ॐ उज्जृम्भाय नमः ॐ कमलासनसंस्तुताय नमः ॐ एकवर्णाय नमः ॐ द्विवर्णाय नमः ॐ त्रिवर्णाय नमः ॐ सुमनोहराय नमः ॐ चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ॐ अहर्पतये नमः ॐ अग्निगर्भाय नमः ॐ समिगर्भाय नमः ॐ विश्वरेतसे नमः
नमः ॐ सुरारिघ्नाय नमः ॐ हरोद्वर्णाय नमः ॐ शुभकराय नमः ॐ वसावाय नमः ॐ वतुवे सभर्त्रे नमः ॐ पूष्णे नमः ॐ गभस्तिने नमः ॐ गहनाय नमः ॐ चन्द्रवर्णाय नमः ॐ कलाधाराय नमः ॐ मायाधराय नमः ॐ महामायिने नमः ॐ कैवल्याय नमः ॐ सकलात्मकाय नमः ॐ विश्वयोनये नमः ॐ अमेय आत्मने नमः ॐ तेजो निधये नमः ॐ अनामयाय नमः ॐ परमेष्टिने नमः ॐ परब्रह्मणे नमः ॐ वेदगर्भाय नमः ॐ विरद्वपुषे नमः ॐ पुलिन्दकन्यभर्त्रे नमः ॐ महासारस्वतार्वृताय नमः ॐ आश्रितखिलदात्रे नमः ॐ जोरघ्राय नमः ॐ रोगनसनाय नमः ॐ अनन्तमूर्तये नमः ॐ आनन्दाय नमः ॐ शिकान्तिकृतकेतनाय नमः ॐ दम्भाय नमः ॐ परमदम्भाय नमः ॐ महादम्भाय नमः ॐ वृक्षापतये नमः ॐ कर्णोपत्तदेहाय नमः ॐ कर्णतीतविग्रहाय नमः ॐ अनीश्वराय नमः ॐ अमृताय नमः ॐ प्राणाय नमः ॐ प्राणायामपारणाय नमः ॐ विरुद्धहन्त्रे नमः ॐ विरघ्नाय नमः ॐ रक्तश्यामगलाय नमः ॐ महते नमः ॐ सुब्रह्मण्याय नमः ॐ गुहाय नमः ॐ ब्रह्मण्याय नमः ॐ वंशावृद्धिकाराय नमः ॐ ब्राह्मणप्रियाय नमः ॐ अक्षयाफलप्रदाय नमः ॐ वेदवेद्याय नमः ॐ श्रीसुब्रह्मण्यस्वामिने नमः नानाविधपरिमलवस्त्रपुष्पाणि समर्पयामि। शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् नित्यानन्द परमशिवोऽहम् ॐ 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 धूर्वसिधूर्वधूरन्तधूर्दयोस्मान्धूर्वन्धोर्वयं वयं धूर्वामस्त्वं देवानामसि नस्यमं वप्रितमं जुष्टतमं वह्नितमं देवहूतामृतमसेर्हवृतानन्त्रिकुमस्वमाह्वामित्रिस्त्वाक्षिषा प्रेक्षे माभिर्वासंविक्खामात्वाहिगुंसिषुं श्रीवल्लीदेवसेनासमेतस्य सुब्रह्मण्यस्वामिने नमः धूपमाघ्रापयामि।
दीपः ओम दीप्यस्वजात वेदो भक्तं निरृतिं मम पशु कृष्णमह्यमावह जीवनं जदिशो दिशा मानो हिगुंसि जात वेदो कामश्वं परिशं जगते अभिभ्रदज्ञागहिष्यामा परिपातया श्रीवल्लीदेवसेना समेत श्री सुब्रह्मण्य स्वामिने नमः दीपं दर्शयामि अथ नैवेद्यम् ओम अमृते अमृतोद्भवे अमृतवर्षिणी अमृतम् श्रावय श्रावय स्वाहा श्रीवल्लीदेवसेना समेत श्री सुब्रह्मण्य स्वामिने नमो नमः अमृतम् महानैवेद्यम् निवेदयामि कर्पूरनीराजनम् ओम तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् ओम तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् ओम तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नो षण्मुखः प्रचोदयात् श्रीवल्लीदेवसेना समेत श्री सुब्रह्मण्य स्वामिने नमः कर्पूरनीराजनम् संदर्शयामि रक्षान्धारयामि नित्यानन्द परमशिवोऽहम्
शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् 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 ॐ नित्यानन्द पूर्वांग पूजा ओदे नित्यानंदेश्वर परमशिव ब्रह्मोत्सव वी आर ऑफरिंग आवर रेस्पेक्ट्स एंड डीप हार्टफेल ग्रैटिट्यूड टू देवी मारियम्मन हु इज द डेटी ऑफ द संगा फॉर प्रोटेक्शन एंड गिविंग द अटमोस्ट केयर एंड सिक्योरिटी टू द होल आदिनम एंड अवर संगा इट्सेल्फ ओम धूर्वसिधूर्वधूरन्तं धूर्वदयोऽस्मान्धूर्वटिदं धूर्वयं वयं धूर्वामस्तं देवानामसदस्तिदमं वप्रतमं जुष्टतमं वह्नितमं देवोतमतमसेहवृद्धारं दृग्मस्वमाह्वा मित्रसत्त्वा चक्षुषा प्रेक्षेमाविर्मा संविक्ता मात्वायिकं दिशं धूपमाघ्रापयामि अथ दीपः ओम उद्दीप्य स्वजात वेदो भग्नम निर्मा पशोकश्च मह्यमा वह जीवनम च दिशो दिशा मानोहिकं सीजात वेदो कामश्वं पुरुषं जगते अविभृतज्ञा गहिष्यामा परिपातक दीपं दर्शयामि ओम अमृते अमृतोद्भवे अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा अमृतं महानिवेद्यं निवेदयामि कर्पूरनीराजनम् ॐ नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नियताः प्रणतास्मताम् कर्पूरनीराजनं सन्दर्शयामि रक्षां धारयामि शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द
शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् नित्यानन्द परमशिवोऽहम् ॐ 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 नित्यानन्द परमशिवोऽहम् नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द ॐ सोमोवा एतस्य राज्यमादत्ते यो राजा सन्राज्यो वा सोमेन यजते देवसुवा मेधानि हवीगुंषि भवन्ति य एतावन्तो वै देवानागुंसवाः त एवास्मै सवान् प्रयच्छन्ति नैनः पुनः सुवन्ते राज्याय देवसुराजा भवति श्रीनित्यान्दे श्रीपराशक्तिसमेत श्रीनित्यान्दे शर परमशिवाय नमः अलङ्कारदीपं सन्दर्शयामि ॐ अग्निर्नः पातु कृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणं हविरासं जुहोतन यस्य भान्ति रश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा श्रीनित्यान्देश्वरीपराशक्तिसमेत श्रीनित्यान्देश्वर परमशिवाय नमः नक्षत्रदीपं सन्दर्शयामि ॐ सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् सभूमिं विश्वतो भृत्वा अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येशानः यदन्नेनातिरोहति एतावानस्य महिमा अतो जायागिश्च पुरुषः पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादूर्ध्व उदैत्पुरुषः पादोऽस्येहाद्भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि
तस्माद्विराडजायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इद्म शरद्धविः सप्तस्यासन् परिधयः त्रिसप्तः समिध कृताः देवा यद्यज्ञं तन्वानाः अबध्नन् पुरुषं पशुं तं यज्ञं बर्हिषि प्रोक्षन्ने पुरुषं जातमग्रतः तेन देवा अजचन्त साध्यार्षयश्च ये तस्माद्यज्ञात् सर्वहुतः संभृतं वृषदाज्यं पशुगस्तागश्चक्रे वायव्याने आरण्यां ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावोह जज्ञिरे तस्मात् तस्माज्जात अजावजः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू कावूरुपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यकृतः ऊरो तदस्य यद्वैष्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोसूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्यासीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तत पद्भ्यां भूमिर्दिश श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्यधीरः नामानि कृत्वाभिवदन्यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् अमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसा च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदध्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमस परस्तात् तमेवं विद्वान् अमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेधसः यो देवेभ्यातपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मजे रुचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम्
अश्विनौ व्यात्तम् इष्टं मनीषान् अमुं मनीषान् सर्वं मनीषान्। ओम शांति शांति शांतिः। ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाति भवे भवस्वमां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलभिकरणाय नमो बलभिकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः। राजाधिराजाय प्रसज्ञसाहिने नमो वयं वै श्रवणाय कुर्महे। समे कामां कामकामाय मह्यं कामेश्वरो वै श्रवणो ददातु। कुबेराय वै श्रवणाय महाराजाय नमः। ॐ न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भाति गतोऽयमग्निः। तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति। श्रीनित्यान्दे श्रीपराशक्तिसमेत श्रीनित्यान्देश्वर परमशिवाय नमः। कर्पूरनीराजनं सन्दर्शयामि। Nityananda Paramashivoham.
शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् नित्यानन्द परमशिवोऽहम् ॐ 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 नित्यानन्द परमशिवोऽहम् अथ धूपः ॐ धूरसि धूर्वधूर्वन्तं धूर्वतयोऽस्मान् धूर्वितं धूर्वयं वयं धूर्वामस्त्वं देवानामसि सस्तितमं पप्रितमं जुष्टतमं मह्नितमं देवभूतमृतमसेरभिर्दानं त्रिगुंहस्वमाह्वा मित्रस्य त्वाचक्षुषा प्रेक्ष्य माभिर्मा संविग्था मा त्वा हिगुंसिषं श्रीनित्यान्दे श्रीपराशक्तिसमेत श्रीनित्यान्देश्वर परमशिवाय नमः धूपमाघ्रापयामि अथ दीपः ॐ मुद्दीप्य स्वजातवेदोपग्निरतिं मम पशुगस्तमह्यमावह जीवनं च दिशो दिश मानो हिगुंसि जातवेदो गामश्यं पुरुषं जगत् अभिभृतज्ञाकहि श्रियामापरिपादय श्रीनित्यानन्दे श्रीपराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः दीपं दर्शयामि अथ नैवेद्यम् अमृते अमृतोद्भवे अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा श्रीनित्यानन्देश्वरी पराशक्तिसमेत श्रीनित्यानन्देश्वर परमशिवाय नमः अमृतं महानैवेद्यं निवेदयामि कर्पूरनीराजनम् ॐ तन्महेशाय विद्महे वाग्विशुद्धाय धीमहि तन्नः शिवप्रचोदयात् तन्महेशाय विद्महे वाग्विशुद्धाय धीमहि तन्नः शिवप्रचोदयात् तन्महेशाय विद्महे वाग्विशुद्धाय धीमहि तन्नः शिवप्रचोदयात् कर्पूरनीराजनं सन्दर्शयामि रक्षान्धारयामि शिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द
first offering to be offered at the lotus feet of Nityandeshwari Parashakti Samedarshan Nityandeshwara Paramashiva is the offering of Chaturvedam. దేవదేవోత్తమ దేవత సార్వభౌమ అఖిలాండ కోటి బ్రహ్మాండ నాయక శ్రీ నిత్యానందేశ్వరి పరాశక్తి సమేత శ్రీ నిత్యానందేశ్వర పరమశివ చతుర్వేద ప్రియ చతుర్వేదమవధారయ్య. పురోహితయజ్ఞస్య దేవం ఋత్వజం హోతారం రత్నధాతామం హరిః ఓం హరిః ఓం. ఇషేత్వోర్జేత్వా వాయవస్తోపాయవస్తదేవో వః సవితా ప్రార్పయజుశ్రేష్టతమాయ కర్మణే హరిః ఓం హరిః ఓం. అజ్ఞ ఆయాహి వీతయే ఘృణానో హవ్యదాతయే నిహోతా సత్సి వరిహిషి హరిః ఓం హరిః ఓం. షణ్ణో దేవీరభీష్టయాపో భవంతు పీతయే సంయోరభిస్రవంతునః హరిః ఓం. ద నెక్స్ట్ ఆఫరింగ్ టు బి ఆఫర్డ్ అట్ ద ఫీట్ ఆఫ్ నిత్యానందేశ్వరి పరాశక్తి సమేత శ్రీ నిత్యానందేశ్వర పరమశివ ఇస్ ద ఆఫరింగ్ ఆఫ్ ద ఆగమ శ్లోకాస్ ఫ్రమ్ ద నిత్యానంద జ్ఞాన పద్ధతి. దేవదేవోత్తమ దేవత సార్వభౌమ అఖిలాండ కోటి బ్రహ్మాండ నాయక శ్రీ నిత్యానందేశ్వరి పరాశక్తి సమేత శ్రీ నిత్యానందేశ్వర పరమశివ ఆగమశ్లోక ప్రియ ఆగమశ్లోకానవధారయ. శ్రీభగవానువాచ అతి కౌతూహలావృష్ట పృచ్చస్యేతృణు ప్రియే యన్మే నేత్రాంతరే వన్హిర్ యద్వామృతమనుత్తమం. ద నెక్స్ట్ ఆఫరింగ్ టు బి ఆఫర్డ్ అట్ ద ఫీట్ ఆఫ్ నిత్యాందేశ్వరి పరాశక్తి సమేత శ్రీ నిత్యాందేశ్వర పరమశివ ఇస్ ద ఆఫరింగ్ ఆఫ్ ద స్తోత్రం. దేవదేవోత్తమ దేవత సార్వభౌమ అఖిలాండ కోటి బ్రహ్మాండ నాయక శ్రీ నిత్యానందేశ్వరి పరాశక్తి సమేత శ్రీ నిత్యానందేశ్వర పరమశివ స్తోత్ర ప్రియ స్తోత్రమవధారయ. ఓం నమో భగవతే సదాశివాయ సకలతత్వాత్మకాయ సర్వమంత్రస్వరూపాయ సర్వయంత్రాధిష్ఠితాయ సర్వతంత్రస్వరూపాయ సర్వతత్వవిదూరాయ బ్రహ్మరుద్రావతారిణే నీలకంఠాయ పార్వతీమనోహరాయ సోమసూర్యాగ్నిలోచనాయ భస్మోద్ధూళిత విగ్రహాయ మహామణిముకుటధారణాయ మాణిక్యభూషణాయ సృష్టిస్థితి ప్రళయకాలరౌద్రావతారాయ దక్షాధ్వరధ్వంసకాయ మహాకాలభేదనాయ మూలాధారైకనిలయాయ తత్వాతీతాయ గంగాధరాయ సర్వదేవాధిదేవాయ షడాశ్రయాయ వేదాంతసారాయ త్రివర్గసాధనాయ అనంతకోటిబ్రహ్మాండనాయకాయ వాసుకితక్షకార్కోటకశంఖగుళికపద్మమహాపద్మేతి అష్టమహానాగకులభూషణాయ ప్రణవస్వరూపాయ చిదాకాశాయ ఆకాశదిక్స్వరూపాయ గ్రహనక్షత్రమాలినే సకలాయ కలంకరహితాయ సకలలోకైకకర్త్రే
सकललोकैकभर्त्रे सकललोकैकसंहर्त्रे सकललोकैकगुरवे सकललोकैकसाक्षिणे सकलनिगमगुह्याय सकलवेदान्तपारगाय सकललोकैकवरप्रदाय सकललोकैकशङ्कराय शशाङ्कशेखराय शाश्वतनिजावासाय निराभासाय निरामयाय निर्मलाय निर्लोभाय निर्मदाय निश्चिन्ताय निरहङ्काराय निरङ्कुशाय निष्कलङ्काय निर्गुणाय निष्कामाय निरुपद्रवाय निरवद्याय निरन्तराय निष्कारणाय निरन्तकाय निष्प्रपञ्चाय निस्सङ्गाय निर्द्वन्द्वाय निराधाराय निरागाय निष्क्रोधाय निर्मलाय निष्पापाय निर्भयाय निर्विकल्पाय निर्भेदाय निष्क्रियाय निस्थूलाय निःसंशयाय निरञ्जनाय निरुपमविभवाय नित्यशुद्धबुद्धपरिपूर्णसच्चिदानन्दाद्वयाय परमशान्तस्वरूपाय तेजोरूपाय तेजोमयाय जय जय रुद्र महारौद्र भद्रावतार महाभैरव कालभैरव कल्पान्तभैरव कपालमालाधर खट्वाङ्ग खड्ग चर्म पाशाङ्कुश डमरु शूल चाप बाण गदा शक्ति भिन्दिपाल तोमर मुसल मुद्गर पाश परिघ भुषुण्डि शतघ्नि चक्राद्यायुध भीषणकर सहस्रमुखदंष्ट्राकरालवदन विकटाट्टहास विस्फारितब्रह्माण्डमण्डल नागेन्द्रकुण्डल नागेन्द्रहार नागेन्द्रवलज नागेन्द्रचर्मधर मृत्युञ्जय त्र्यम्बक त्रिपुरान्तक विश्वरूप विरूपाक्ष विश्वेश्वर वृषभवाहन विषभूषण विश्वतोमुख सर्वतो रक्ष रक्षमां ज्वल ज्वल महामृत्युम् अपमृत्युभयं नाशय नाशय चोरभयं उत्सादय उत्सादय विषसर्पभयं शमय शमय चोरान् मारय मारय मम शत्रून् उच्चाटय उच्चाटय त्रिशूलेन विदारय विदारय कुठारेण भिन्धि भिन्धि खड्गेन छिन्धि छिन्धि खट्वाङ्गेन विपोथय विपोथय मुसलेन निष्पेषय निष्पेषय बाणैः सन्ताडय सन्ताडय रक्षांसि भीषय भीषय भूतानि विद्रावय विद्रावय कूष्माण्ड मारीच वेताल ब्रह्मराक्षसगणान् सन्त्रासय सन्त्रासय माम् अभयं कुरु कुरु वित्रस्तं माम् आश्वासय आश्वासय नरकभयान् माम् उद्धर उद्धर सञ्जीवय सञ्जीवय शत्रुभ्यां माम् आप्यायज आप्यायज दुःखातुरं माम् आनन्दय आनन्दय शिवकवचेन माम् आच्छादय आच्छादय मृत्युञ्जय त्र्यम्बक सदाशिव नमस्ते नमस्ते द नेक्स्ट ऑफरिंग टू बी ऑफर्ड
feet of Nityandeshwari Parashakti Sameta Shri Nityandeshwara Paramashiva is the offering of the Dravida Vedam. దేవదేవోత్తమదేవతా సార్వభౌమ అఖిలాండ కోటి బ్రహ్మాండ నాయక శ్రీ నిత్యానందేశ్వరి పరాశక్తి సమేత శ్రీ నిత్యానందేశ్వర పరమశివ ద్రావిడ వేద ప్రియ ద్రావిడ వేదమవధారయ. మందిరమావదు నీరు వానవర్ మేలదు నీరు சுந்தரமாவது நீர் தொடிக்கப்படுவது நீரே தந்திரமாவது நீர் சமயத்தில் உள்ளது நீர் செந்துவை மாயுதை பங்கன் திரு ஆலவாயான் திருநீலே வேதத்தின் உள்ளது நீரு வெம்புவை தீப்பது நீரு போதம் தருவது நீரு உண்மை உள்ளது நீரே. திருச்சிற்றம்பலம். దేవదేవోత్తమం దేవతా సార్వభౌమం అఖిలాండ కోటి బ్రహ్మాండ నాయకం శ్రీ నిత్యానందేశ్వరి పరాశక్తి సమేతం శ్రీ నిత్యానందేశ్వర పరమశివం అష్టపుష్పైరభ్యర్చ. ఓం హాం శివాసనాయ నమః. ఓం హాం శివమూర్తియే నమః. ఓం హాం హోం శివాయ నమః. ఓం హాం హృదయాయ నమః. ఓం హీం శిరసే నమః. ఓం హూం శిఖాయ నమః. ఓం హీం కవచాయ నమః. ఓం సహస్రాయ నమః. ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवोऽहम् ॐ नित्यानन्द परमशिवो you all, let you all open all your three eyes and manifest the powers of Mahasadashiva. Om Nityananda Paramashivoham. ॐ व्योम व्योमाय विद्महे सूक्ष्म सूक्ष्माय धीमहि तन्नः सूक्ष्म प्रचोदयात्. सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरीनारायणि नमोऽस्तु ते. हंसहंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयात्. श्री नित्यानन्देश्वरी पराशक्ति समेत श्री नित्यानन्देश्वर परमशिवाय नमः. కర్పూర నీరాజనం సందర్శయామి. స్వస్తి ప్రజాభ్య పరిపాలయంతాం న్యాయేన మార్గేణ మహిర్మహిషా. గోబ్రాహ్మణేభ్య శుభమస్తు నిత్యం.
लोका समस्ता सुखिनो भवन्तो काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशो यमशो वरहितः ब्राह्मणा सन्तु निर्भयाः इति स्वस्ति मन्त्रार्था सत्या सफला भवन्तो इति भवन्तो महान्तो न गृह्णन्तो तथास्तु दुर्जन सज्जनो भूयात् सज्जन शान्तिमाप्लुयात् शान्तो मुच्येत बन्देभ्यः मुक्तश्चान्यान् विमोचयेत् इति भवन्तो महान्तो न गृह्णन्तो तथास्तु अपुत्रा पुत्रिणः सन्तु पुत्रिणः सन्तु पौत्रिणः अधना सधना सन्तु जीवन्तु शरदर्शतम् इति भवन्तो महान्तो न गृह्णन्तो तथास्तु राजा धर्मपतिः प्रजा सुचरिताः पूजाधना सज्जनाः षट्कर्म प्रवरा द्विजाः प्रतिदिनं विद्या अनवद्या सदा वाणी सन्निहिता चिरं कविमुखैः सानन्दमव्याकुलाः सर्वे सन्तु वैदिकधर्म अनुष्ठाकारः सौजन्यसन्तोषिणः इति स्वस्ति मन्त्रार्था सत्या सफला भवन्तो इति भवन्तो महान्तो न गृह्णन्तो येषां देवदेवानां महादेवानाम् अखिलाण्डकोटिब्रह्माण्डनायकानां सकलभूयिष्ठिस्थितिसंहारतिरोभाव अनुग्रहाज्ञपञ्चकृत्यपरायणानाम् आदिमध्यान्तरहितानाम् अप्रमेयपराक्रमाणां तत्त्वार्थगोचराणां श्रीनित्यानन्देश्वरीपराशक्तिसमेत श्रीनित्यानन्देश्वरपरमशिवस्वरूपाणां श्री आदिगुरु अरुणगिरियोगीश्वरस्वरूपाणां श्रीकालभैरवमहाकालीस्वरूपाणां श्रीकैलासोन्नतद्वादशान्तश्यामलापीठारूढानां श्रीमीनाक्षीसुन्दरेश्वराभिन्नस्वरूपाणां परशिवपुत्ररत्नकुमारगुरुमन्यतुल्यावतारानां श्रीपार्वतीस्तन्यपाननभृतिव्यज्ञानविश्रुत सकलनिगमागमसारभूतद्राविडवेदप्रवर्तकानां श्रीमत्परमशिवकरुणासमधिगतमुक्तामयचतुरश्रयानस्थापकानां शैवसमयकर्तॄणां सर्वज्ञपीठारूढानां श्रीजगद्गुरु श्रीज्ञानसम्बन्धदेशिकस्वामिनां अवतारभूतानां तत्त्वनरुद्रतसर्वज्ञपीठारूढानां तज्ज्ञानसाम्राज्यशासकानां त्रिनवद्युत्तरद्विशततमगुरुमहासन्निधानानां महानिर्वाणिपीठस्य अष्टोत्तरसहस्रश्रीमहामण्डलेश्वरानां श्रीमत्परमहंसानां परिव्राजकाचार्यवर्यानां सच्चिदानन्दप्रणवस्वरूपाणां श्रोत्रियब्रह्मनिष्ठानां नित्योत्सवनित्यमङ्गलनित्यकल्याणनित्यर्जितनित्यानन्दपीठमहासंस्थान महासिंहासनपीठकर्तॄणां जगद्गुरूणां भगवान् शीलश्री परमहंसनित्यानन्दश्री ज्ञानसम्बन्धदेशिकपरमाचार्यस्वामिनां पादारविन्दयोः भक्तिसिद्धिः समेषां सहकुटुम्बानां सकलैश्वर्यप्राप्तिः गुरुकृपाकटाक्षसिद्धिः क्षेमस्थैर्यवीर्यविजय आयुरारोग्य ऐश्वर्याणाम् अभिवृद्धिः अरोगदृढगात्रतासिद्धिः आचन्द्रार्कवंशाभिवृद्धिः धर्मार्थकाममोक्षचतुर्विधफलपुरुषार्थसिद्धिः सर्वेषां मनसा चिन्तित सत्कार्यानुकूलसिद्धिः श्रीसर्वदेवदेवीस्वरूपस्य सद्गुरुनित्यानन्ददेवस्य पादारविन्दयोः अचञ्चला भक्तिसिद्धिः श्रीसद्गुरुप्रसादेन सकुटुम्बस्य ज्ञानवैराग्यजीवन्मुक्तिप्राप्तिश्च भूयात् इति भवन्तो महान्तो न गृह्णन्तो तथास्तु सर्वेषां शान्तिर्भवतु तथास्तु समस्तसन्मङ्गलानि सन्तु तथास्तु सर्वत्र नित्यानन्दध्वजारोहणं भवतु तथास्तु सर्वेषां भगवान् शीलश्रीपरमहंसनित्यानन्दश्री ज्ञानसम्बन्धदेशिकपरमाचार्यस्वामिनां परिपूर्णकृपाकटाक्षसिद्धिः अस्तु तथास्तु अयं धर्मः उत्तरोत्तरम् अभिवृद्धिरस्तु तथास्तु सर्वं श्रीसद्गुरुपादुकार्पणमस्तु ॐ नित्यानन्दं मङ्गलं कल्पवृक्षाय मङ्गलं ज्ञानदायिने सदाशिवाय श्रीनित्यानन्देश्वराय मङ्गलं मङ्गलं श्रीविद्याम्बायै मङ्गलं कामदायिन्यै सर्वमङ्गलदात्री नित्यानन्देश्वर्यै मङ्गलं मङ्गलं गुरुदेवाय मोक्षमूलाय मङ्गलं परावतारनित्यानन्दाय गुरवे मङ्गलम् मूलमन्त्रं यथाशक्ति जप्त्वा
ओम यत्किंचित् कर्म देवेश सदा सुकृतदिष्कृतम् तन्मे शिवपदस्तस्य भुङ्क्षक्षभय शंकर शिवो धाता शिवो भोक्ता शिवः सर्वम् इदं जगत् शिवो यदि सर्वत्र यशिवः सोऽहमेव तु। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्छते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत् सर्वं सद्गुरुपादुकार्पणमस्तु। ॐ नित्यानन्दम्। नमः शिवोऽहम्।